श्री श्रीराघवाष्टकस्तोत्रा राघवं करुणाकरं मुनिसेवितं सुरवन्दितं जानकी वदनारविन्दं दिवाकरं गुणभाजनं वालिसूनुहितैषिणं हनुमत्प्रियं कमलेक्षणं या तु धानभयङ्करं प्रणमामि राघवकुञ्जरम् मैथिलीकुचभूषणामलनीलमौक्तिकमीश्वरं रावणानुजपालनं रघुपुङ्गवं मम दैवतम् नागरिवनिताननाम्बुजबोधनीयकलेवरं सूर्यवंशविवर्धनं प्रणमामि राघवकुञ्जरम् शातकुम्भमयूरनेत्रविभूषणेन विभूषितं चारुनूपुरहारकौस्तुभकर्णभूषणभूषितं भानुवंशविवर्धनं प्रणमामि राघवकुञ्जरम् दण्डकाख्यवनेरतामरसिद्धयोगिगणाश्रयं शिष्टपालनतत्परं धृतिशालि पार्थकृतस्तुतं कुम्भकर्णभुजा भुजङ्गविकर्तने सुविशारदं लक्ष्मणानुजवत्सलं प्रणमामि राघवकुञ्जरम् केतकीकरवीरजातिसुगन्धिमाल्यसुशोभितं श्रीधरं मिथिलात्मजाकुचकुङ्कुमारुणवक्षसं देवदेवमशेषभूतमनोहरं जगतां पतिं दासभूतभयापहं प्रणमामि राघवकुञ्जरम् यागदानसमाधिहोमजपादिकर्मकरैर्द्विजै गदानसमाधिहोमजपादिकर्मकरैर्द्विजै वेदपारगतैर् ताटकावधहेतुमङ्गदतातवालिनुषूदनम् पैतृकोदितपालकं प्रणमामि राघवकुञ्जरम् लीलयाखरदूषणादिनिशाचराशुविनाशनं रावणान्तक अच्युतं हरियूथकोटिगणाश्रयम् नीरजानन अम्बुजाङ्ग्रियुगं हरिंभुवनाश्रयं देवकार्यविचक्षणं राघवकुञ्जरम् कौशिकेन सुशिक्षितास्त्रकलापमायतलोचनम् चारुहासमनाथबन्धुमशेषलोकनिवासिनं वासवादिसुरारिरावणशासनं च पराङ्गतिं नीलमेघनिभाकृतिं प्रणमामि राघवकुञ्जरम् राघवाष्टक इष्टसिद्धिद च्युताश्रयसाधकं मुक्तिभुक्तिफलप्रदं धनधान्यसिद्धिविवर्धनं कटाक्षदमादरेण सदा जपेत् रामचन्द्रपदाम्बुजद्वयसन्ततार्पितमानसा राम राम नमोऽस्तु ते जय रामभद्र नमोस्तु ते रामचन्द्र नमोऽस्तु ते जय राघवाय नमोस्तु ते देवदेवनमोऽस्तु ते जय देवराज नमोस्तु ते वासुदेव नमोस्तु ते जय वीरराजनमोऽस्तु ते इति श्रीराघवाष्टकस्तोत्रं सम्पूर्णम्